योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारम् अस्माभिः वैशाखमासे कृष्णपक्षे अष्टम्यां परं नवम्यां तिथौ बुधवासरे एतदनुसारं मयिमासस्य एकविंशतितमे दिनाङ्के 25 वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकम् अस्माभिः एतस्य विवेकचूडामणिरिति ग्रन्थस्य समाश्रयः क्रियते। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः अज्ञाननिवारणाय मोहनाशाय भ्रमनिवृत्त्यै भ्रान्तेः अपनयनाय विविधान् उपायान् दर्शयन्ति। तदर्थम् अस्माभिः काचित् यात्रा क्रियते। अत्र पद्यं वर्तते नाहं जीवः परं ब्रह्मेत्येतद्व्यावृत्तिपूर्वकं वासनावेगतः प्राप्त स्वाध्यासापनयं कुरु। नाहं जीवः अपितु ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति। भगवद्गीतायां भगवता यदुक्तं वर्तते वास्तविकरूपेण अस्माभिः स्वपरिचयः अनेन प्रकारेण देयः भवति। यदि कश्चित् पृच्छति यद् भवान् कः, तर्हि मूलरूपेण अस्माभिः परिचये किं वक्तव्यं भवति? परिचये वक्तव्यं भवति यद् अहं परमात्मनः अंशः। अथवा कश्चित् पृच्छति भवतां कः परिचयः, तर्हि अस्माभिः
इदं पद्यं वक्तव्यं भवति। नाहं जीवः परं ब्रह्म। एतदस्माभिः स्वपरिचये वक्तव्यं भवति। यद् अहं जीवः नास्मि, अहं परमात्मनः, अहं परं ब्रह्म अस्मि इति वस्तुतः अस्माभिः वक्तव्यं भवति। नाहं कर्ता, नाहं भोक्ता, नाहं देहः, नाहं मनः, नाहं इन्द्रियं वा इन्द्रियाणि, नाहं बुद्धिः। एवं प्रकारेण व्यतिरेकपद्धत्यापि अस्माभिः स्वपरिचयं दातुं शक्यते। भगवत्पादाः पाठयन्ति यद् अनेन प्रकारेण परिचयः भवतु, निजपरिचयः भवतु, किन्तु अहं परं ब्रह्म अस्मि। प्रायः सर्वेषामपि जीवानाम् इयमेव यात्रा वर्तते यद् अत्र अस्माभिः अनया यात्रया स्वलक्ष्यं साधनीयं वर्तते। वयं सर्वेपि पथिकाः। मानवजन्मनि मानवयोनौ परमात्मना विशेषतः अवसरः प्रदीयते यद् एतस्मिन् जन्मनि तु अयं मां प्राप्स्यति एव। तर्हि यात्रायाम् अस्माभिः अनेन प्रकरणेन लक्ष्यं साधनीयमस्ति इति भगवत्पादानां वचनम्। पश्चादुक्तं वर्तते अहं सर्वव्यापी, अहं शाश्वतरूपेण सनातनरूपेण परं सत्यरूपेण विराजमानः अस्मि। नैरन्तर्येण यदि अस्माकं मनसि अयं विचारः चलति चेत् अध्यास अपनयं कुरु इति विचिन्त्य अर्थात् कीटभ्रमरन्यायेन यथा एकः कीटः सततं चिन्तयति यदहं भ्रमरः अस्मि, अहं भ्रमरः अस्मि, कालक्रमेण सः कीटः भ्रमरत्वं प्राप्नोति। तद्वद् अहं ब्रह्मास्मि, अहं ब्रह्मास्मि इति अनवरततया जीवेन तच्चिन्तनं चिन्त्यते वा विधीयते चेद् अयं जीवः पुनः ब्रह्मत्वं प्राप्नोति इति कृत्वा एव परमात्मना तद् उदाहरणं जगति स्थापितं स्यात् येन मनुष्यः कदाचित् विश्वसिति। तद् उदाहरणं श्रुत्वा तदुदाहरणं दृष्ट्वा मनुष्यः कदाचित् तथा चिन्तयेत् यद् अयं कीटः सततं भ्रमरस्य चिन्तनं करोति चेत् भ्रमरत्वं प्राप्नोति चेत् अहमपि ब्रह्मणः चिन्तनं विधास्यामि चेत् ब्रह्मत्वं प्राप्स्यामि। एतादृशः एकः विश्वासः अस्मासु दृढः भवेत्। तदर्थं जगति परमात्मना इदम् उदाहरणं प्रदत्तं स्यात्। तर्हि एवं प्रकारेण यदि मनुष्यस्य चिन्तनमस्ति, अत्र अध्यात्मग्रन्थानां पठनावसरे पठनेन वा तद्वत् महापुरुषाणां सान्निध्येन वा अध्यात्मयात्रायाः अनुसरणेन वा साधना आराधना उपासनया वा अस्माभिः एतदेव चिन्तनीयमस्ति। कथनस्य तात्पर्यं चिन्तनं मननं निदिध्यासनम् इति अस्माकं दायित्वम्, अस्माकं कार्यं। यदि किमपि कर्तव्यमस्ति अस्माभिः दिवसे चेत् चिन्तनं कर्तव्यम्। यदि अस्माभिः दिवसे किमपि विशिष्टं कर्तव्यमस्ति चेत् पठितस्य श्रुतस्य शास्त्रस्य मननं कर्तव्यम्। यदि आदिनम् अस्माभिः किमपि कर्तव्यमस्ति चेत् निदिध्यासनं कर्तव्यम्। कारणं निदिध्यासनमित्येतत् पूर्णबोधस्य कारणम्। तेन निदिध्यासनेन किं भवति? तर्हि बोधः पूर्णबोधः भवति। अतएव अस्माभिः
उक्तं, किन्तु निदिध्यासनस्य यात्रा तावत्कालपर्यन्तं पूर्णा न भवति यावत्कालपर्यन्तं श्रद्धापूर्वकं शास्त्राणि न श्रूयन्ते। वयं सद्गुरुं महापुरुषान् ध्यानेन न शृण्मः तावत्कालपर्यन्तं निदिध्यासनस्य स्थानं पदं सोपानं कदापि नागच्छति। श्रवणं तु गुरोः पूर्वं मननं तदनन्तरं निदिध्यासनमित्येतत् पूर्णबोधस्य कारणम्। शुकरहस्योपनिषदि एवं प्रकारेण उक्तं वर्तते यदस्माभिः आदौ तु केवलं सश्रद्धं श्रोतव्यं। शास्त्रस्य गुरुवाक्यस्य सत्यबुद्ध्यावधारणं सा श्रद्धा कथिता सद्भिः यया वस्तुपलभ्यते। विवेकचूडामणौ एव भगवत्पादैः प्रोक्तं वर्तते यदियं श्रद्धा अस्ति। श्रद्धायाः व्याख्या, श्रद्धायाः लक्षणम् एवं प्रकारेण दत्तं वर्तते यत् शास्त्रस्य एवं च गुरुवाक्यस्य। अत्र गुरुवाक्यस्य इत्यस्य शब्दस्यापि बहु महत्त्वपूर्णः अर्थः भवति। अहं पञ्जाबक्षेत्रं स्मरामि। पञ्चनद प्रदेशः वा पञ्चनदीनां प्रदेशः इति पञ्जाब इति स्मर्तव्यं भवति। कारणं तेषां धर्मग्रन्थः वर्तते, तत्र ये निवसन्ति ते सर्वेपि एकस्य ग्रन्थस्य आश्रयं कुर्वन्ति। एवं च सः ग्रन्थः वर्तते गुरुग्रन्थ। गुरुग्रन्थः इति तेषाम् एकः धार्मिकग्रन्थः। यदि श्रद्धा द्रष्टव्या अस्ति, यदि भावः द्रष्टव्यः वर्तते, गुरौ एवं च शास्त्रे विश्वासः वा श्रद्धा द्रष्टव्या अस्ति, विश्वासः द्रष्टव्यः अस्ति चेदेकवारं तत्र सुवर्णमन्दिरं गन्तव्यं भवति। यदुच्यते गुरुणा, यदुच्यते तेन ग्रन्थेन, यदुच्यते तत् सश्रद्धं तैः सर्वैः स्वीक्रियते एव। अन्यत् किमपि द्वितीयं प्रयोजनं कारणं च नास्ति। जो बोले सो निहाल, सत श्री अकाल। एवं प्रकारेण यद् भावपूर्वकम् उच्यते, स्वीक्रियते, ग्रन्थनिष्ठा तु तेषां द्रष्टव्या भवति। एका या ग्रन्थनिष्ठा वर्तते, यदि भवन्तः ग्रन्थनिष्ठा इति शब्दं ज्ञातुम् इच्छन्ति तर्हि एकवारं तु तत्र अमृतसरं सुवर्णमन्दिरं गन्तव्यं। गुरुग्रन्थः कारणं गुरुणा यदुक्तं तद्वाक्यम् एव अस्माकं कृते ग्रन्थः इति गुरुग्रन्थः। यथा अस्माकं परम्परायां भगवद्गीतायाः महत्त्वं प्रमाणरूपेण वर्तते। वेदाः श्रीकृष्णवाक्यानि ब्रह्मसूत्राणि चैव हि समाधिभाषाव्यासस्य प्रमाणं तच्चतुष्टयं। तत्र वेदाः वेदोऽखिलो धर्ममूलम् एवं प्रकारेण यत् स्थानं यद्मानम् अस्माभिः वेदानां यत् सम्माननं क्रियते, भगवद्गीतायाः अध्यात्मग्रन्थरूपेण प्रमाणग्रन्थरूपेण यः अस्माभिः स्वीकारः क्रियते, तादृशीरेव स्वीकृतिः तेषाम् अस्ति गुरुग्रन्थं प्रति। तर्हि यावत्कालपर्यन्तं गुरोः उपस्थितिः, प्रत्यक्ष उपस्थितिः, तावत्कालपर्यन्तं गुरुणा यद्यदुच्यते तत्तद्वाक्यं मम कृते ग्रन्थरूपम् अस्ति। यदा गुरुः प्रत्यक्षः न भवति तदानीं गुरुभिः वा गुरुणा उच्चारितानि यानि वाक्यानि सन्ति तैः वाक्यैः यः एकः ग्रन्थः निर्मितः सः ग्रन्थः एव मह्यं गुरुः। एतादृशी श्रद्धा। गुरुग्रन्थः ग्रन्थगुरुः।
अस्माकं परम्परायां यदि कश्चिदेकः एतादृशः शब्दः द्रष्टव्यः अस्ति चेत् वर्तते गुरुदेवः गुरुदेवः देवगुरुः। द्वयोः शब्दयोः अत्र द्वयोः शब्दयोः इत्यत्र सप्तमी द्विवचनं। द्वयोः शब्दयोः महत्त्वं तु गुरोरेव वर्तते। देवगुरुः गुरुदेवः। शब्दस्य यद् विपरीतत्वं वर्तते तत्र प्राधान्यं तु गुरोरेव भवति। यदा देवगुरुः इति शब्दः अस्माभिः श्रूयते पश्चात् यदि कश्चित् पृच्छति यत् देवगुरु शब्दस्य कः अर्थः, देवगुरु इति शब्दस्य कः अर्थः, तर्हि यदि संस्कृतज्ञः भविष्यति चेत् सः वक्ष्यति यद् देवानां गुरुः इति देवगुरुः षष्ठी तत्पुरुषः समासः भवति। सत्यं। पश्चात् यदि पुनः विपरीतं कृत्वा किञ्चित् उच्यते यत् देवगुरुः इत्यत्र इदानीं गुरुदेवः, तर्हि गुरुदेवशब्दस्य कः अर्थः भवति? तर्हि पुनः उक्तं गुरुः एव देवः इति गुरुदेवः। तर्हि एवं प्रकारेण विग्रहं कृत्वा अर्थात् अयमेव विग्रहः भवति, अनेन प्रकारेणैव अर्थबोधः भवति, किन्तु द्वयोः अपि शब्दयोः महत्त्वं तु गुरोः एव भवति। देवगुरुं वदन्तु वा गुरुदेवः इति वदन्तु, प्राधान्यं तु गुरोरेव वर्तते। तर्हि ग्रन्थनिष्ठा का इति यदि अस्माभिः ज्ञेयमस्ति, पठ्यम् अस्ति चेदेकवारं तत्र गुरुद्वारा अर्थात् गुरुद्वारं गन्तव्यं। गुरुद्वारम् अस्माकं परम्परायां तु कस्मिंश्चित् आश्रमे गुरुः निवसति, तदाश्रमं गत्वा तत्र प्रवेशः क्रियते चेत् अस्माकं कृते तु तदेव गुरुद्वारं। किन्तु तेषां निष्ठा वर्तते उत्तमा, ग्रन्थनिष्ठा गुरुनिष्ठा। तर्हि शास्त्रस्य गुरुवाक्यस्य सत्यबुद्ध्यावधारणं सा श्रद्धा कथिता सद्भिः। शास्त्रे विश्वासः, गुरुवचने च विश्वासः इति श्रद्धा। तर्हि अस्माकं परम्परायां तु गुरुभिरेव ग्रन्थाः उक्ताः सन्ति इति कृत्वा सर्वेपि ग्रन्थाः, अध्यात्ममार्गस्य सर्वेपि ग्रन्थाः गुरुग्रन्थाः। किन्तु तत्र अस्माकं श्रद्धा अस्ति, तत्र अस्माकं विश्वासः अस्ति इति आत्ममन्थनम् अस्माभिः मिलित्वा कर्तव्यं भवति। किन्तु अत्र यत् प्राधान्यं चिन्तनस्य अस्ति, यत् प्राधान्यं मननस्य वर्तते, तदेव प्राधान्यं निदिध्यासनस्यापि वर्तते। अतः निदिध्यासनं यावदस्माभिः काचित् यात्रा कर्तव्या भवति। वर्तमानकाले यदि कुत्रचित् ह्रासः सञ्जातः वर्तते चेत् सः ह्रासः वर्तते निदिध्यासनस्य। शृण्वन्ति वर्तमाने अपि वयं पश्यामः, समाजे बह्व्यः कथाः भवन्ति। श्रीमद्भागवतस्य कथानां बाहुल्यम् इदानीं यावद् वर्तते, पूज्यपादानां दादाजीचरणानां श्रीकृष्णशङ्करशास्त्रीवर्याणां समुपस्थितौ समाजे एतावत्यः कथाः न आसन्, तावत्यः कथाः इदानीं भवन्ति। तस्मिन् समये तु वक्तारः, कथाकाराः अपि विरलाः एवं च न्यूनाः आसन्। वर्तमानकाले तु गृहे गृहे कथाकारः अस्ति। तत्र दूरदर्शने अस्माभिः परिवर्तनं कृत्वा अवलोक्यते चेत् प्रायः सर्वत्र सर्वेषु स्थानेषु कथाः एव चलन्ति। तर्हि कथायाः बाहुल्यं वर्तते चेत् किमर्थं तावत् किमपि परिवर्तनं न दृश्यते? कथामण्डपेपि बहवः महानुभावाः
विराजमानाः सन्ति तादृशमपि नास्ति यत् कथाः भवन्ति किन्तु श्रोतारः न सन्ति, एतदपि नास्ति, श्रोतारः अपि सन्ति, प्रचुरमात्रायां सन्ति, संख्याबाहुल्येन वर्तते, तथापि तर्हि श्रोतारः सन्ति, तदनन्तरं मन्तारः आगच्छन्ति, तदनन्तरं निदिध्यासतारः, अर्थात् निदिध्यासनम् अपि एकं महत्त्वपूर्णं सोपानं वर्तते। कथामण्डपे स्थित्वा श्रोतारः शृण्वन्ति, पश्चात् चिन्तनं नास्ति, मननं नास्ति, निदिध्यासनं तु चर्चा एव नास्ति इति कृत्वा ते फलं न प्राप्नुवन्ति। एवं च तदर्थं श्रीमद्भागवत महापुराणस्य माहात्म्ये उक्तं वर्तते, यदा गोकर्णः कथां करोति विमानम् आगच्छति, केवलं धुन्धुकारिं गृहीत्वा गच्छति। गोकर्णः कथयति, ओ महाशयाः, विष्णुदूताः, भगवद्दूताः, किमर्थम् अनेन प्रकारेण भेदः भवद्भिः कृतः? अत्र तु बहवः मम निर्मलः श्रोतारः, निर्मलाः श्रोतारः सन्ति, श्रोतारो मम निर्मलाः, तर्हि एतेभ्यः विमानं नास्ति, एतस्मै एकस्मै विमानं वर्तते, किम् एतैः न श्रुतम्, अनेन एव श्रुतम्? तस्मिन् समये तत्र ते वदन्ति, श्रवणं तु अत्र सर्वैः कृतं, न तथा मननं कृतम्। श्रवणं तु कृतं सर्वैर्न तथा मननं कृतम् इति कृत्वा अत्र फलभेदः वर्तते। फलभेदः, कथाश्रवणेन यत् फलं प्राप्यते तस्मिन् फले यः भेदः अस्माभिः विहितः, भेदः कृतः, तस्य कारणं वर्तते। ये शृण्वन्ति तेभ्यः विमानं नागच्छति, ये मननं कुर्वन्ति, ये निदिध्यासनं कुर्वन्ति, तेभ्यः विमानम् आगच्छति इति तत्र कथनस्य कथायाः तात्पर्यं वर्तते। अतः मण्डपे स्थित्वा बहुभिः कथा श्रूयते, बहवः कथां शृण्वन्ति, किन्तु विमानम् आगच्छति, कस्मै विमानम् आगच्छति? तर्हि समस्या नास्ति इति न कथयामि, समस्या अस्ति, किन्तु समस्यायाः समाधानमपि तत्रैव प्रदत्तं वर्तते। यदि अस्माभिः तथा चिन्त्यते यद् अहमपि शृणोमि, किमर्थं मह्यं विमानं नागतं वा नागमिष्यति? आगमिष्यति। केवलं श्रवणेन विमानं नागच्छति, मननेनापि आगच्छति। अत्रापि अस्माभिः व्याख्यानावसरे भवादृशाः महानुभावाः नैके अत्र उपस्थिताः सन्ति, नैरन्तर्येण उपस्थिताः भवन्ति, केचन विरलाः महानुभावाः भवन्ति, समये समये ते समुपस्थिताः भवन्ति, किन्तु श्रवणं कुर्वन्ति सर्वे, शृण्वन्ति, किन्तु व्याख्यानानन्तरं श्रुतस्य विषयस्य पुनः अग्रिमं सोपानं नाम मननं कियद्भिः सम्पाद्यते, कियन्तः कुर्वन्ति? तर्हि सन्ति सन्तः कियन्तः। द्वितीयं सोपानमस्ति चिन्तनं वा मननं श्रवणानन्तरं, तदनन्तरं तृतीयं सोपानमस्ति। तृतीयसोपाने के सन्ति इति तु भगवान् एव जानाति। एकः एव समर्थः महापुरुषः महानुभावः विभुवरः अस्ति, यः सर्वं वेत्ति। तर्हि अत्र चिन्तनस्य महिमा दर्शितः वर्तते, मननस्य प्राधान्यं दर्शितं वर्तते। तदनन्तरं निदिध्यासनम् इत्येतत् पूर्णबोधस्य कारणं। तर्हि श्रद्धापूर्वकं शास्त्रश्रवणं गुरुवचने च विश्वासः चेद् यया वस्तूपलभ्यते। अत्र यया नाम तया श्रद्धया, शास्त्रे दृढः विश्वासः, गुरुवचने च पूर्णः दृढः विश्वासः, सा श्रद्धा अस्ति। तया श्रद्धया वस्तु उपलभ्यते। अत्र वस्तु नाम ब्रह्म, पश्चात् ब्रह्म प्राप्तिर्भवति इति स्वयं भगवत्पादैरेव प्रोक्तं वर्तते। अतः तत्तु अस्माभिः स्वीकर्तव्यं भवति। महापुरुषाः वदन्ति चेत् तत्र संशयः न भवति, प्रायः अस्माभिः तत् स्वीकरणीयं भवति। तर्हि नकारात्मकचिन्तनेन
अस्माकं दिवसः न गच्छेत् अपितु सकारात्मकचिन्तनेन अस्माकं यात्रा भवेत्। तदर्थम् अत्र कश्चिदेकः उपायः दर्शितः, किन्तु अन्ततो गत्वा उक्तं यत् एतद् व्यावृत्तिपूर्वकं वासनावेगतः प्राप्त स्वाध्यासापनयं कुरु। इच्छानां प्रतिफलं वर्तते पुनरागमनम्। भवतु एतस्मिन् जन्मनि अस्माभिः विद्याभ्यासः क्रियते, शास्त्रश्रवणं क्रियते, मन्दिरं गम्यते, तीर्थयात्रा क्रियते, एतत् सर्वम् अस्माभिः क्रियते, मिलित्वा वयं कदाचित् कुर्मः। अर्थात् सन्मार्गे अस्माकं स्थितिः, शास्त्रपरम्परायां वयं नैरन्तर्येण चलामः, सत्यं। किन्तु मनुष्यरूपेण मानवजन्म गृहीत्वा अस्माभिः अत्र भूतले आगमनं विहितं, तस्य तदेव कारणं यत् पूर्वजन्मनि काश्चन इच्छाः आसन्, याः इच्छाः पूर्णाः न सञ्जाताः इति कृत्वा अस्माभिः पुनः मानवदेहः सम्प्राप्तः। यथा वपुः प्रादुर्भावादनुमितमहं जन्मनि पुरारे न क्वापि क्वचिदपि भवन्तं प्रणतवान्। वपुः प्रादुर्भावात् अर्थात् शरीरस्य उत्पत्त्या अहम् एतत्तु अवगन्तुम् इच्छामि यत् पूर्वजन्मनि मया सम्यक् प्रकारेण प्रणामाः न कृताः सन्ति। नान्यथा प्रणामस्य फलं तु भवति शरीरात् मुक्तिः। 84 लक्षपरिमितासु योनिषु अस्माभिः न गन्तव्यं भवति। पुनरपि जननं पुनरपि मरणम् इति चक्रं पूर्णं भवति। नमस्कारस्य केवलं तत्फलं वर्तते। शास्त्रे अनेन पद्येन तद् एकं सिद्धं स्पष्टं च भवति। मया देहः प्राप्तः अर्थात् पूर्वजन्मनि मया नमस्कारः न कृतः, सम्यक् प्रकारेण नमस्कारः न कृतः। कथनस्य तात्पर्यम् एकस्मिन् नमस्कारे तावती शक्तिः वर्तते यत् पुनः शरीरं गृहीत्वा आगन्तव्यं न भवति। अनुमितमहं जन्मनि पुरारे हे सोमनाथ न क्वापि क्वचिदपि भवन्तं प्रणतवान्। सम्यक् प्रकारेण अहं प्रणामं न कृतवान् वा न कृतवती, तेन कारणेन मया पुनः इदं शरीरं प्राप्तमस्ति इति अत्र निगदितं प्रोक्तं। तर्हि अहम् अपरिच्छिन्नः, अहं न शरीरं न मनः न बुद्धिः। मम अंतःकरणे याः इच्छाः सन्ति ताः सर्वाः इच्छाः अपि अहं नास्मि इति भावः यदा भवति, अहम् इच्छा नास्मि। भवतु मनुष्यशरीर, न केवलं मनुष्यशरीरे अपितु यत्र यत्र शरीरमस्ति तत्र तत्र इच्छा वर्तते। यथा यत्र यत्र धूमस्तत्र तत्र वह्निः, तद्वद् यत्र यत्र शरीरं तत्र तत्र इच्छा, यत् इदमपि वक्तुं शक्यते। किन्तु शनैः शनैः अद्य कदाचित् एकस्मिन् दिवसे 1000 इच्छाः मयि समुत्पन्नाः भवन्ति, द्वितीय दिवसे एका इच्छा अपि न्यूना भवति चेदपि उत्सवः कर्तव्यः इति अस्माकं भारतीयं चिन्तनं वर्तते। एका इच्छा प्रतिदिनं प्रतिक्षणं कदाचित् न्यूना भवति, क्षीणा भवति चेत् तस्य उत्सवः अस्माभिः कर्तव्यः। ओ अद्य तु एका इच्छा न्यूना जाता। अद्य कदाचित् मनोरथः भवति यद् मया सम्यक् प्रकारेण विदेशयात्रा कर्तव्या अस्ति। द्वितीय दिवसे पुनः कदाचित् शास्त्राध्ययनेन शास्त्रश्रवणेन सद्गुरोः सान्निध्येन कदाचित् तादृशः विचारः आगच्छति, न विदेशयात्रायाम् इदानीं मम मनः नास्ति, तीर्थयात्रा कर्तव्या, विदेशयात्रा न कर्तव्या। तर्हि इयमपि एका प्रगतिः। चिन्तने अस्माकम् ऊर्ध्वगमनं वर्तते, चिन्तनेन अस्माकम् ऊर्ध्वगमनम् अस्ति, तस्यापि उत्सवः कर्तव्यः इति अस्माकं परम्परायां महापुरुषैः प्रोक्तं वर्तते। यद् एकापि इच्छा विगतेषु दिवसेषु मयि या एका इच्छा आसीत् सा इच्छा वा तासु इच्छासु इदानीम् इयम् एका इच्छा कदाचित् न पूर्णा भविष्यति चेदपि चलिष्यति, तत्र पुनः इच्छा नास्ति।
भोजनविषये कदाचित् काचित् इच्छा भवति, यद् अद्य तु एतद् भोक्तव्यमस्ति। पश्चात् विचारः आगच्छति, यत् प्राप्यते, यद् भोजनं सिद्धमस्ति तदस्माभिः कर्तव्यम्, एतत् पक्तव्यं, पाकशालायाम् इदम् अद्य भोजनं भवतु इति अस्माभिः न वक्तव्यं भवति। एवं च न विवक्षा अपि भवति, यत् परिवेशितं तत् स्वीकृतं, यत् प्राप्तं तत् पर्याप्तम्। एवं प्रकारेण यदि अस्माकं चित्तवृत्तिः भवति चेदपि शास्त्रश्रवणस्य इदम् एकं फलं वर्तते। तर्हि अत्र भगवत्पादाः अस्माकम् अन्तःकरणे याः विविधाः इच्छाः, ये विविधाः मनोरथाः सन्ति, तत्र शनैः शनैः क्षीणत्वम् आगच्छति चेदपि उत्सवः कर्तव्यः। कारणं तृष्णा न जीर्णा वयमेव जीर्णा। पूर्वमपि अस्माभिः उक्तं वर्तते, इदं शरीरं वृद्धत्वं प्राप्नोति, किन्तु एतस्मिन् शरीरे यदि इच्छाः सन्ति चेत् ताः इच्छाः वृद्धत्वं न प्राप्नुवन्ति, तरुण्यः भवन्ति इच्छाः। किन्तु तृष्णा न जीर्णा वयमेव जीर्णा। शरीरस्य पतनं भवेत् तत्पूर्वं सर्वासामपि इच्छानां पतनं यदि भवति चेत् अयमेव मोक्षः। इयमपि एका मोक्षस्य परिकल्पना शास्त्रपरम्परायां दत्ता वर्तते। श्वासाः पूर्णाः भवन्ति, इच्छाः पूर्णाः न भवन्ति चेत् मृत्युः। किन्तु श्वासाः अवशिष्टाः सन्ति, किन्तु इच्छाः सर्वाः अपि पूर्णाः जाताः वा सर्वाः अपि इच्छाः इदानीं मृताः चेदयं मोक्षः। मोक्षमीमांसा यदा शास्त्रपरम्परायां मोक्षप्राप्त्यै ये विविधाः उपायाः निर्दिष्टाः सन्ति, तत्र अयमपि एकः उपायः। इच्छाराहित्यं जीवनम्, अर्थात् मोक्षः। इदानीम् इच्छा नास्ति। का इच्छा नास्ति? कदाचित् एका इच्छा वर्तते मोक्षस्य, कदाचित् तादृशी अवस्था आगच्छति यद् न मोक्षस्याकाङ्क्षा भवविभववाञ्छापि च न मे। एतादृशमपि वाक्यं मुखात् निस्सरति, सहजावस्थायां निस्सरति चेदपि उत्तमं। किन्तु तस्मिन् समये अस्माभिः स्वमूल्याङ्कनं कर्तव्यं भवति, यद् अहं यद् उक्तवान् तत् केवलं वाचा उक्तवान् वा अहं मनसा अपि तथा चिन्तयामि। तेन प्रकारेण यदि किमपि कर्तुं शक्यते, किमपि कुर्मः चेत् तस्य एकः सन्तोषः भवति इति अत्र अस्माभिः अवगन्तव्यम्। अर्थात् यया इच्छया अस्माकम् आत्मकल्याणमस्ति सा इच्छा यदि परिपालनीया वर्तते चेत् परिपालनीया। यस्याम् इच्छायाम् अस्माकं कल्याणं वर्तते, यथा सात्विक्यः अपि इच्छाः भवन्ति। यथा अहं मन्दिरं गन्तुम् इच्छामि, मया सोमनाथं गन्तव्यमस्ति, तत्र गत्वा मया स्थातव्यमस्ति। न केवलं महाशिवरात्रिमध्ये अहं रात्रौ गच्छामि, कदाचिदहं अन्येषु दिवसेषु अपि एकस्मिन् दिवसे तत्र गत्वा शान्त्या उपविश्य अहं भगवद्भजनं भगवद्ध्यानं कर्तुं शक्नोमि चेत् मया तत् करणीयमस्ति। तर्हि तीर्थक्षेत्रे स्थित्वा इयमपि एका इच्छा वर्तते, किन्तु एतस्याः इच्छायाः शुभः परिणामः अस्ति। तीर्थयात्रायाः मनोरथः भवति चेत् उत्तमा इच्छा वर्तते। मोक्षस्य इच्छा उत्तमा इच्छा वर्तते। महापुरुषाणां सङ्गतिः उत्तमा इच्छा वर्तते। सत्सङ्गः उत्तमा इच्छा वर्तते। सेवा उत्तमा इच्छा वर्तते। यदहम् अद्य शुश्रूषामि अर्थात् सेवां कर्तुम् इच्छामि, शास्त्रस्य गुरोः परम्परायाः कस्यापि वृक्षस्य कस्यापि सेवानां कस्यापि सेवा, किन्तु सेवायाः मनोरथः भवति चेदपि इयम् एका उत्तमा इच्छा वर्तते, अयम् उत्तमः मनोरथः अस्ति। एवं च तादृशः यदि मनोरथः अस्मासु समुत्पन्नः भवति चेत् पुनः भागवतस्य माहात्म्ये, पद्मपुराणान्तर्गत भागवत माहात्म्ये
उक्तं वर्तते यद् मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव। हे केशव, अहं तव दासः इति कृत्वा त्वया मम मनोरथः पूर्णः कर्तव्यः भवति इति दायित्वं तव, न इदं मदीयं दायित्वम् अपि तु भवतां दायित्वं वर्तते। यद् मया इदानीम् इच्छाः न क्रियन्ते, संकल्पाः न क्रियन्ते, प्रतिज्ञाः न क्रियन्ते, अपि तु शिवसंकल्पाः क्रियन्ते चेत् पुनः तेषां शिवसंकल्पानां परिसमाप्तिस्तु भवता एव कर्तव्या भवति। तर्हि एवं प्रकारेण यदि मनुष्यः चिन्तयति चेत् भ्रमनिवारणं भविष्यति। पुराकाले योगिनः, सन्यासिनः, साधवः, महापुरुषाः एकस्मात् स्थानात् द्वितीयं स्थानं, ततश्च तृतीयं स्थानम् एवं प्रकारेण परिव्राजकरूपेण सदा सर्वदा परिभ्रमन्ति स्म। किमर्थं? भ्रमणेन कदाचित् भ्रमणा नष्टा भवति, भ्रमणेन भ्रमणा नष्टा भवति इति कृत्वा तेषां भ्रमणमपि तादृशं भवति येन भ्रमणायाः निवृत्तिर्भवेत्। अत्र उक्तं स्वाध्यासापनयं कुरु, अर्थात् भ्रान्त्या निवृत्तिः वा भ्रान्तेः निवारणम्। एतद् प्रोक्तं, सम्यक् प्रोक्तं, एतत् प्रोक्तं, सम्यक् प्रोक्तं। तर्हि अस्माभिरपि तद् एकमेव अस्माभिः ध्यानेन श्रोतव्यम् अस्ति। तर्हि कथनस्य तात्पर्यं, नाहं जीवः परं ब्रह्म एतद् व्यावृत्तिपूर्वकं, व्यावृत्तिपूर्वकम् अर्थात् सम्यक् प्रकारेण आत्मतत्त्वस्य परिचयपूर्वकम् एतत् श्रवणं। वासनावेगतः प्राप्त स्वाध्यासापनयं कुरु, तेन अज्ञाननिवारणं भविष्यति इति पुनः एकः उपायः भगवत्पादैः दर्शितः। वयं वास्तविकरूपेण धन्याः यद् भगवत्पादानाम् अयं ग्रन्थः अस्माभिः सम्प्राप्तः। पुनश्च कालः अत्र पूर्णतां गच्छति इति कृत्वा अत्र द्वाभ्यां श्लोकाभ्यां सत्रमिदं भगवच्चरणयोः समर्प्यते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।